Hâm phẩm mâm hâm sâm tầm băm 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 mầm mâm hâm hâm sầm sầm tâm tâm bầm bầm chắp chắp chuyên chim chuyên chim ram ram ह्रीं ह्रीं दावै दावै नमो रते भगवते श्रीमते। ॐ ह्रीं क्रों मम पापं खण्डे खण्डे जहि जहि दह दह पच पच पचे पचे। ॐ नमो अरं झं छुं श्रीं हं सं छं त्वं रः यः सः क्षां क्षीं क्षुं क्षीं क्षीं क्षुं क्षुं क्षं क्षः श्रीं ह्रां ह्रीं ह्रूं ह्रीं ह्रीं ह्रूं ह्रौं ह्रं ह्रः ह्रां ह्रीं द्रवै द्रवै नमो रते भगवते श्रीमते ठ अस्माकं श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। एवमस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवद् अर्हत् सर्वकृपरमेष्टि परम पवित्राय नमो नमः। अस्माकं श्री शान्ति भट्टारक पाद पद्म प्रसाद सद्धर्म शिवलायुरारोग्यैश्वर्याभिवृद्धिरस्तु सद्धर्म सशिष्य शिष्यवर्गाभिस्तु नः। ओम रश्वादेशी वडमान पर्यन्ता चतुर्विंशति अर्हन्तो भगवन्तः सर्वज्ञः परमङ्गलाम्बेः अस्माकं इहामुत्र च सिद्धिं तन्वन्तु सद्धर्म कार्येषु इहामुत्र च सिद्धिं पृच्छन्तु नः। ॐ नमो हृदे भगवते श्रीमते श्रीमत्पार्श्वतीर्थङ्कराय श्रीमन्नत्रयरूपाय दिव्यतेजोमूर्तये प्रभामण्डलमण्डिताय द्वादशगणसहिताय अनचतुष्टय सहिताय सर्वक्षण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोषरहिताय चत्वारि संयुक्ताय परमेष्टि पवित्राय सम्यक् स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक्यमहिताय अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन विधि सुखासत्पदाय त्रैलोक्य वशंकराय सत्यज्ञानाय सत्यब्रह्मणे बृहत् फलामण्डल पंडिताय ऋषिहारिका शावक शाविका प्रमुखित संगो सर्वनाशनाय ख्यातिकरं शंकराय अजनाय अभवाय अस्माकं श्री श्रीमान अभिषेक जयंती मवई निवासिना सपरिवारा एवं श्री श्रीमान गौरव जी रजनी जी एवं मेघ जी के शीघ्र स्वास्थ्य लाभ हेतु सुपुरा निवासिना सपरिवारा एवं श्री श्रीमान अशोक जैन जी के श्रीमती मीना जी आगरा निवासिना सपरिवारा एवं श्री श्रीमान प्रभु कुमार जी की उषा जी राजा जी इंदौर निवासिना सपरिवारा एवं श्री श्रीमान रविकांत जी शुभम जी हिमांशु जी मंजू जी सविता जी सुनीता जी ममता जी रिंकी जी एवं अभय दानम संयुक्त परिवार से एवं ज्ञान दानम गुरुकुल के सभी साथ छात्र छात्राएं व्याधिं किनन्तु व्याधिं किनन्तु व्याधिं किनन्तु। श्री जिनाभिषेक पूजन प्रसादात् अस्माकं सेवकानां सर्वदोषोक शोक पीडा विनाशनं भवतु। ॐ नमो हृदय भगवते कृष्णनाशय दोषकल्मषाय दिव्यतेजमूर्तये नमः। श्री शान्तिनाथाय शान्तिकराय सर्वविघ्नविनाशनाय सर्वरोगविनाशनाय सर्वपर्कचितोपद्रवविनाशनाय सर्वशान्तिकराय। ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्रं अस्य वसनं मम सर्वविघ्नं शान्तिं कुरु कुरु मम सर्वतुष्टिं कुरु कुरु मम सर्वपुष्टिं कुरु कुरु स्वाहा। मम कामं प्रतिकामं बलिकामं कुरु कुरु स्वाहा। यत्सुखं त्रिषु लोकेषु व्याधिव्यसनवर्जितम् अभयं।